ईपीजी पाठशालाई सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। परिभाषायाः अवतरणं, परिभाषायाः अर्थविवरणं, परिभाषायाः ज्ञापकत्वं, ज्ञापकत्वविषये अन्येषाम् आशयः, निष्कृष्टपरिभाषार्थवर्णनम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वं पञ्चसु पाठेषु असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः विचारः कृतः। तत्र किं नाम अन्तरङ्गत्वं, किं नाम बहिरङ्गत्वम् इति विषये बहुधा चर्चा कृता। तदनन्तरं जातस्य बहिरङ्गस्य असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा असिद्धत्वं बोधयति। एवमेव समकालप्राप्तबहिरङ्गस्यापि असिद्धत्वं बोधयति इति ज्ञातम्। ततः परं जातबहिरङ्गासिद्धत्वविषये ज्ञापकत्वं, समकालप्राप्तबहिरङ्गासिद्धत्वविषये च ज्ञापकत्वं तत्र प्रतिपादितम्। तथैव परिभाषायाः लिङ्गं किम् इति विषये अन्तरङ्गशास्त्रत्वं परिभाषायाः लिङ्गम् इत्यपि तत्र निरूपितम्। ततः परम् उत्तरपदाधिकारे इयं परिभाषा प्रवर्तते न वा इति विषये उत्तरपदाधिकारेपि अन्तरङ्गपरिभाषा प्रवर्तते एव। भादिकारे तु परस्पर असिद्धत्वेन लिङ्गाभावात् परिभाषा न प्रवर्तते इति विचाराः तत्र निरूपिताः। सम्प्रति नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषाम् अधिकृत्य पठामः। तत्र आदौ अवतरणग्रन्थः एवं विद्यते। नन्वेवम् अक्षद्यूः इत्यादौ बहिरङ्गस्य ऊठः असिद्धत्वात् आन्तरङ्गः यण् न स्यात् इति। तत्र अक्षद्यूः इति रूपविषये असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः स्वीकारे दोषः प्रसक्तः। अक्षद्यूः इति रूपं कथं भवति इति आदौ परिशीलयामः। अक्षैः दीव्यति इत्यर्थे अक्षोपपदात् दिवुधातोः क्विप्रत्ययः। अयञ्च क्विप्रत्ययः सर्वलोपि प्रत्ययः, अतः किमपि न भवति। अक्षा दिव्, अक्षा भिस् दिव् इति भवति। इदानीं क्विबन्तस्य प्रातिपदिकसंज्ञायां प्रातिपदिकावयवत्वेन भिषः लुग् भवति। लुगि सति अक्षा दिव् इति जायते। इदानीम् अत्र क्विपः प्रत्ययलक्षणं स्वीकृत्य अत्र छोस्सूडनुनासिके च इत्यनेन छस्य वस्य च सतुक्कस्य छस्य वस्य च क्रमात् शा ऊठ् एतावादेशौ स्तः अनुनासिके क्वौ झलादौ च इति इत्यर्थकेन अत्र दिव् इति वकारस्य ऊठ् भवति। ऊठ् इत्यत्र ठकारस्य इत्संज्ञा ऊ इति शिष्यते। अक्ष दि ऊ इति स्थिते इदानीम् इकोयणचि इत्यनेन यणादेशे सति अक्षद्यूः इति भवति।
कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुपि सुप्रत्यये ऋत्वे विसर्गे अक्षद्युः इति रूपं भवति। अत्र एवं शङ्का विद्यते, अक्षदि उ इत्यवस्थायाम् अत्र इको एणचि इत्यनेन यणादेशः कृतः। इदानीं यणादेशः अत्र न प्राप्नोति। कथमिति चेत् पूर्वम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अस्माभिः पठिता। तत्र अन्तरङ्गे कर्तव्ये बहिरङ्गस्य असिद्धत्वं भवति इति च ज्ञातं। प्रकृते अत्र यणादेशः यदा कर्तुं वयम् उद्युक्ताः तदानीं यणादेशकार्यम् अन्तरङ्गं भवति। कुतः यणादेशस्य अन्तरङ्गत्वम् इति चेत् ऊठः बहिरङ्गत्वं यणादेशस्य अन्तरङ्गत्वम्। ऊठः बहिर्भूतक्विब्निमित्तकत्वेन बहिरङ्गत्वं, ततोपि अन्तर्भूत उ निमित्तकत्वेन यणादेशस्य अन्तरङ्गत्वम्। अतः अन्तरङ्गे यणादेशे कर्तव्ये बहिरङ्गस्य ऊठः असिद्धत्वे सति इदानीम् अच्परकत्वाभावात् यणादेशस्य अप्रवृत्तौ अक्षद्युः इति रूपमेव न सिद्ध्यति। अतः तद्रूपसाधनार्थं न जानन्तर्ये बहिष्त्वप्रक्लुप्तिः इति एषा परिभाषा शास्त्रे स्वीकृता। नाजानन्तर्ये बहिष्त्वप्रक्लुप्तिः इति परिभाषायां नाजानन्तर्ये बहिष्त्वप्रक्लुप्तिः न अजानन्तर्ये बहिष्त्वप्रक्लुप्तिः इति त्रीणि पदानि सन्ति। अजानन्तर्ये इत्यत्र अचः आनन्तर्यम् अजानन्तर्यं तस्मिन् अजानन्तर्ये। भाष्ये असिद्धं बहिरङ्गमन्तरङ्गे इत्युक्त्वा नाजानन्तर्ये इति वक्ष्यामि इत्युक्तम्। अतः अत्र नाजानन्तर्ये इति सप्तमी अस्ति। सप्तम्याः आकाङ्क्षा शान्त्यर्थम् अन्तरङ्गे इति पदस्य नाजानन्तर्ये इत्यत्र अनुवृत्तिः स्वीकर्तव्या। अजानन्तर्ये इति अन्तरङ्गे इत्यस्य विशेषणम्। एवञ्च अजानन्तर्ये अन्तरङ्गे कार्ये कर्तव्ये बहिष्त्वप्रक्लुप्तिः न बहिरङ्गशास्त्रस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इति। परिभाषायाः अर्थः एकवारं सम्यक् अस्माभिः परिशीलयामश्चेत् एवं भवति। अज्निष्ट अन्यानन्तर्यनिमित्तके अन्तरङ्गे कर्तव्ये बहिरङ्गस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं न इति। प्रकृते अत्र अक्षद्युः इत्यत्र अन्तरङ्गशास्त्रं यण्शास्त्रमस्ति इति ज्ञातं। तादृश यण्शास्त्रस्य अज्निश्च अन्यानन्तर्यनिमित्तकत्वम् अस्ति। अत्र अक्षद्दि उ इत्यवस्थायाम् उकारे परे खलु यणादेशः। अतः अज्निश्च अन्यानन्तर्यनिमित्तकत्वं यणादेशस्य अस्ति। तादृशे अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गशास्त्रस्य ऊठादेशशास्त्रस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं न भवति। असिद्धत्वं न भवति इति कथनात् तत्र ऊकारः ऊठ् तथैव तिष्ठति। तदानीं यणादेशे सति रूपं सिद्ध्यति। अस्यां परिभाषायाम् आनन्तर्यम् इति पदमस्ति। आनन्तर्यं नाम अव्यवधानम्। अव्यवधानम् एकस्य अव्यवधानमिति कथं वक्तुं शक्यते? एकस्य एकेन अव्यवधानं वक्तुं न शक्यते। एक एव पदार्थः तत्र अस्ति खलु। अतः अव्यवधानं द्वयोरेव सम्भवति। अतः अज्निश्च अन्यानन्तरनिमित्तकत्वं द्वयोः सम्भवति। अत्र अक्षद्युः इत्यत्र यणादेशः सिद्ध्यति इति। अत्र जातबहिरङ्गस्यैव असिद्धत्वम् अनया परिभाषया बोध्यते। अस्याः परिभाषायाः ज्ञापकं किम् इति इदानीं किञ्चित् परिशीलयामः। अस्याः परिभाषायाः ज्ञापकमस्ति
షత్వతుకోరసిద్ధः ఇది సూత్రస్థం తుగ్రహణం. షత్వతుకోరసిద్ధः इति सूत्रार्थः एवमस्ति. षत्वे तुकि च कर्तव्ये एकादेशशास्त्रम् असिद्धं भवति इति. उदाहरणमस्ति अधीत्य प्रेत्य कोशिचत् इत्यादीनि. तत्र प्रथमतः अधीत्य इति रूपविषये वयं परिशीलनं कुर्मः. अधीत्य इत्यत्र इङध्ययने इति धातुः अस्ति. अयं धातुः नित्यम् अधिपूर्वः. तादृश अधिपूर्वक इङध्ययने इति धातोः त्वा प्रत्ययः समानकर्तृकयोः पूर्वकाले क्त्वा इति सूत्रेण त्वा प्रत्ययः. अयञ्च क्त्वा प्रत्ययः कृत् प्रत्ययः. अतः अधि इ त्वा इत्यवस्थायाम् इदानीं त्वान्तं कृदन्तमस्ति. अतः गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः. गतिकारक उपपदानां कृदन्तेनैव समासः. सुबुत्पत्तेः पूर्वं कृदन्तेनैव समासः इत्यनेन कुगतिप्रादयः इत्यनेन समासः. समासे सति अधि इ त्वा इत्यवस्थायाम् इदानीं यदा समासः कृतः तदानीं समासे संहिता नित्या. संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति कथनात् अत्र संहितायाः नित्यत्वात् संहिताकार्यं सवर्णदीर्घः अधि इ अनयोः सवर्णदीर्घः भवति. सवर्णदीर्घे सति अनन्तरम् इदानीं त्वाप्रत्ययस्य समासे अनै पूर्वे क्त्वोल्यपु इत्यनेन ल्यबादेशः कर्तव्यः. ल्यबादेशः कर्तव्यः इति चेत् ल्यबादेशः कृतः. ल्यबादेश अनन्तरम् इदानीं ह्रस्वस्य पिति कृततुकु इत्यनेन तुगागमः कर्तव्यः. तुगागमः कर्तव्यः इति चेत् ह्रस्वान्तस्य ह्रस्वस्य तुगागमः भवति. इदानीं प्रकृते अधि य इत्यस्ति. अत्र दीर्घः अस्ति, ह्रस्वः नास्ति. ह्रस्वस्य अभावात् अत्र तुगागमः न प्राप्नोति. तदानीं षत्वतुकोरसिद्धः इति सूत्रेण षत्वे तुकि च कर्तव्ये एकादेशशास्त्रमसिद्धं भवति इति बोधनात् प्रकृते अत्र तुगागमे कर्तव्ये एकादेशशास्त्रं सवर्णदीर्घशास्त्रम् असिद्धं भवति. असिद्धत्वे सति तत्र ह्रस्वः अस्ति इति मत्वा तुगागमः प्रवर्तते. तथा चेत् अधीत्य इति इष्टं रूपं सिद्ध्यति. एवमेव प्रेत्य इत्यत्र प्र इत्युपसर्गपूर्वक इण् गतौ इति धातोः समासे अनै पूर्वे समानकर्तृकयोः पूर्वकाले इत्यनेन त्वाप्रत्ययः. त्वाप्रत्यये पूर्वोक्तरीत्या अत्रापि कृदन्तेन समासे सति. समासे संहितायाः नित्यत्वात् तत्र आद्गुणः इत्यनेन गुणे सति प्रे इति भवति. त्वाप्रत्ययस्य ल्यबादेशे प्रे य इति स्थिते इदानीं ह्रस्वस्य प्रतिकृतितुकु इत्यनेन तुगागमः कर्तव्यः इति चेत् अत्र ह्रस्वस्य अभावात् तुगागमः न प्राप्नोति. तदा अनेन सूत्रेण तुकि कर्तव्ये एकादेशशास्त्रस्य गुणस्य असिद्धत्वबोधनात् अत्र तुगागमः प्रवर्तते. तुगागमे सति प्रेत्य इति रूपं भवति. अधीत्य प्रेत्य इत्यादीनि अव्ययानि भवन्ति. अत्र इदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषां स्वीकुर्मश्चेत् अत्र तुग्रहणं नावश्यकम् इत्युच्यते. कथम् इति चेत् अत्र अधि इ य इति स्थिते अधि इ य इति स्थिते सवर्णदीर्घः कृतः. सवर्णदीर्घः बहिरङ्गः भवति. कथं सवर्णदीर्घः बहिरङ्गः भवति
इति चेत् पदद्वयसम्बन्धी वर्णद्वयापेक्षत्वेन। अधीति एकं पदम्, ई त्वा इति अपरं पदम्, अतः पदद्वयसम्बन्धी वर्णद्वयापेक्षत्वेन सवर्णदीर्घः बहिरङ्गः भवति। तादृशे बहिरङ्गस्य सवर्णदीर्घस्य केवलं ह्रस्वन्निमित्तीकृत्य जायमानः तुगागमः अन्तरङ्गः भवति। अन्तरङ्गत्वे सति अन्तरङ्गे तुगागमे कर्तव्ये बहिरङ्गस्य सवर्णदीर्घस्य असिद्धत्वात् अत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया तुकः सवर्णदीर्घस्य असिद्धत्वात् ह्रस्वान्तत्वेन तुकः सिद्धौ तुग्रहणम् अस्मिन् सूत्रे षट्पदकोरसिद्धः इति सूत्रे तुग्रहणं व्यर्थम्। तुग्रहणं व्यर्थीभूय एवं ज्ञापयति नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति इमां परिभाषां ज्ञापयति। ज्ञापितायां किं भवति? अज्निष्ठ अन्यानन्तरे निमित्तकम् अन्तरङ्गशास्त्रं तुगागमशास्त्रमस्ति। तादृशे तुगागमे कर्तव्ये बहिरङ्गस्य सवर्णदीर्घस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इति बोधयति। बोधयति चेत् इदानीं ह्रस्वान्तत्व अभावात् तुगागमः न प्राप्नोति। एवमेव प्रेत्य इत्यत्रापि तुगागमः न प्राप्नोति। तत्र तुगागमसाधनार्थं षट्पदकोरसिद्धः इति सूत्रे तुग्रहणं स्वांसे चरितार्थं भवति। तुक्साधनार्थं सूत्रे तुगसिद्धवचनं स्वांसे चरितार्थम्। अत्र पदद्वयसम्बन्धिवर्णद्वयापेक्षं बहिरङ्गम् इति पूर्वं तत्र प्रेत्य अधीत्य इति रूपाणां निष्पत्तिवेलायाम् उक्तं। पदद्वयसम्बन्धिवर्णद्वयापेक्षं बहिरङ्गम् इत्यत्र किं प्रमाणमस्ति? वस्तुतः तत्र सवर्णदीर्घकार्यम् अधीत्य इत्यत्र सवर्णदीर्घकार्यं, प्रेत्य इत्यत्र गुणकार्यञ्च धातूपसर्गकार्यमस्ति। धातूपसर्गकार्यम् अन्तरङ्गम् इति व्यवहारः अस्ति खलु इति चेत् पूर्वमेव असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायां पूर्वं धातुः उपसर्गेण युज्यते वा साधनेन युज्यते वा इति पाठविचारसन्दर्भे तत्र एकः परिष्कारः कृतः। यद् उपसर्गनिमित्तम् उपसर्गाश्रितं तादृशं कार्यम् अन्तरङ्गं भवति इति। प्रकृते अधीत्य इत्यत्र गुणः, अधीत्य इत्यत्र सवर्णदीर्घः, प्रेत्य इत्यत्र गुणश्च तादृशं कार्यं नास्ति, केवलम् उपसर्गाश्रितं कार्यं नास्ति। अतः धातूपसर्गं कार्यम् अन्तरङ्गं, धातूपसर्गकार्यम् अन्तरङ्गम् इति वक्तुं न शक्यते इति। तर्हि पदद्वयसम्बन्धिवर्णद्वयापेक्षं बहिरङ्गम् इति उच्यते। तत्र किं प्रमाणम् इति चेत् न धातुलोपार्थात्के इति सूत्रे भाष्यकारेण एवमुक्तम्। उपेद्धः प्रेद्धः इत्यत्र बहिरङ्गो गुणः अन्तरङ्गः प्रतिषेधः इति। उपेद्धः प्रेद्धः इत्यत्र उप इत्युपसर्गपूर्वक इन्धीदीप्तौ इति धातोः क्तप्रत्ययः। तप्रत्ययन्निमित्तीकृत्य इन्धी इन्ध् धातौ विद्यमान नकारस्य अनिदितां हलोपदायाः इति इच्छनेन न लोपेशति। तत्र नधातुलोपार्थात्के इति सूत्रस्य अर्थः एवं तदा वक्तव्यः। आर्धधातुकनिमित्तलोपे सति गुणवृद्धि न भवतः इति कथयामश्चेत् अत्र आर्धधातुकतप्रत्ययनिमित्तलोपः अस्ति, नकारलोपः, अतः अत्र गुणः न भवति इति चेत् उपेद्धः इत्यत्र उपाइद्धः इत्यवस्थायाम् आद्गुणः इत्यनेन यः गुणः क्रियते अयमपि गुणः न भवति, न प्राप्नोति। तर्हि दोषः खलु अस्मिन् पक्षे इति चेत् तदानीं भाष्यकारेण उक्तं बहिरङ्गः गुणः अन्तरङ्गः प्रतिषेधः। बहिरङ्गः गुणः, गुणः बहिरङ्गः, कुतः गुणः बहिरङ्गः इति चेत् पदद्वयसम्बन्धी वर्णद्वयापेक्षत्वेन गुणः बहिरङ्गः, प्रतिषेधः अन्तरङ्गः इत्युक्तम्। अतः अनेन भाष्येण पदद्वयसम्बन्धी वर्णद्वयापेक्षं बहिरङ्गमिति भाष्यकाराणाम् आशयः इति। एवमेव संयोगान्तस्य लोपः इति सूत्रे भाष्येपि शुद्ध्युपास्यः इत्यत्र
यणः पदद्वयसम्बन्धिवर्णद्वयापेक्षत्वेन बहिरङ्गत्वम् इत्युक्तम्। अतः पदद्वयसम्बन्धिवर्णद्वयापेक्षं बहिरङ्गम् इति विचारः भाष्यसम्मतः अस्ति। अतः अत्र गुणस्य सवर्णदीर्घस्य च बहिरङ्गत्वं वक्तुं शक्यते इति। अत्र केचन एवं वदन्ति शत्वतुकोरसिद्धः इति सम्पूर्णं सूत्रम् अस्याः परिभाषायाः ज्ञापकमिति वदन्ति। अब ग्रन्थकारेण केवलं शत्वतुकोरसिद्धः इति सूत्रस्थं तुग्रहणं परिभाषायाः ज्ञापकम् इत्युक्तम्। अन्ये तु षत्वग्रहणमपि ज्ञापकम् इति वदन्ति, अपि न तुग्रहणमपि। तुग्रहणस्य ज्ञापकत्वं ग्रन्थकारेण पूर्वम् उक्तमेव। षत्वग्रहणस्य ज्ञापकत्वम् एते कथं वदन्ति इति किञ्चित् परिशीलयामः। षत्वस्य नाम षत्वं तत्र तुक् साधितम् अधीत्य प्रेत्य इत्यत्र षत्वतुकोरसिद्धः इति सूत्रद्वारा तुक् साधितं। कोऽसिचित् इत्यत्र षत्व अभावः अनेन सूत्रेण साध्यते। कोऽसिचित् इति रूपं कथं भवति इति किञ्चित् परिशीलयामः। अत्र वाक्यसंस्कारपक्षे पक्षः स्वीकर्तव्यः। प्रथमतः असिचित् इति रूपं कथं भवति इति पश्यामः। शिचक्षरणे इति धातुः अस्ति। अस्य धात्वादेशः इत्यनेन शकारस्य सकारे सति सिच् इति भवति। अस्य कर्तरि लुङि प्रथमपुरुष एकवचने तिप्रत्यये इतश्च इत्यनेन इकारलोपे धातोः लुङ् लङ् लृङ् ष्वडुदात्तः इत्यनेन अडागमे असिच् त इत्यस्ति। चिलिलुङि इत्यनेन चिलिप्रत्ययः चिलेस्सिचि इत्यनेन सिजादेशे प्राप्ते लिपिसिचिह्वश्च इति सूत्रेण अत्र लिपिधातोः सिचिधातोः ह्वेयि धातोश्च अङ् प्रत्ययः विहितः। प्रकृते अत्र चिलेः अङादेशे सति असिच् आ तु इदानीम् अङ् प्रत्ययः ङित् ङित्वात् अत्र किङिति चैति निषेधात् पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणः न भवति। असिचत् इति रूपं भवति। कः इति रूपं किं शब्दस्य प्रथमाविभक्ति एकवचने किं सु इति स्थिते इदानीं किमः कः इति सूत्रेण किं शब्दस्य कादेशे सति सकारस्य प्रत्ययस्य सकारस्य ऋत्वे विसर्गे कः असिचत्। इदानीं तत्र सकारस्य वस्तुतः कः असिचत् इति स्थितिः। इदानीं वाक्यसंस्कारपक्षः स्वीक्रियते खलु। अतः कस् असिचत् इति। तस्याम् अवस्थायां सकारस्य ससजुषोरुः इत्यनेन ऋत्वे कर् असिचत्। तदनन्तरं रेफस्य उत्वे सति का उ असिचत्। का उ इत्यत्र आद्गुणः इत्यनेन गुणे सति को असिचत्। इदानीं येङः पदान्तादति इत्यनेन पूर्वरूपे कोऽसिचत् इति रूपं भवति। अत्र को असिचत् इत्यवस्थायाम् इदानीम् एकादेशशास्त्रं यदस्ति येङः पदान्तादति इति पूर्वरूपशास्त्रं तच्च शास्त्रं बहिरङ्गं भवति। षत्वशास्त्रम् आन्तरङ्गं भवति। पदद्वयसम्बन्धिवर्णद्वयापेक्षमस्ति एकादेशशास्त्रं। षत्वशास्त्रं तादृशं नास्ति इति एतेषाम् आशयः। अतः षत्वशास्त्रम् आन्तरङ्गं भवति। तदानीम् अन्तरङ्गे षत्वे कर्तव्ये बहिरङ्गस्य एकादेशस्य असिद्धत्वात् अत्र एकादेशस्य असिद्धत्वे षत्वं प्राप्नोति। षत्वं प्राप्ते तद्वारणार्थम् अत्र षत्वं प्राप्नोति। षत्ववारणार्थम् अत्र षत्वतुकोरसिद्धः इति सूत्रे षत्वग्रहणम्। अन्यथा तत्र को इत्यत्र ओकारः अस्ति खलु। ओकारः इन् अस्ति। अतः इणः परत्वात् आदेशप्रत्ययोः इत्यनेन
इण्कुभ्यां परस्य आदेशः प्रत्ययावयवश्च यः सकारः तस्य मूर्धन्यादेशः स्यात् इत्यनेन मूर्धन्यादेशः प्राप्नोति। अतः एवं रीत्या षत्वग्रहणमपि अत्र व्यर्थं व्यर्थीभूय इमां परिभाषां ज्ञापयति इति केचन वदन्ति। परन्तु षत्वग्रहणस्य वैर्ध्यं नास्ति इति ग्रन्थकारः वदति। यथा भवद्भिः किमुक्तं षत्वशास्त्रम् अन्तरङ्गं भवति, एकादेशशास्त्रं पदद्वयसम्बन्धिनिमित्तत्वेन बहिरङ्गं भवति इति भवद्भिः उक्तं। परन्तु षत्वशास्त्रमपि पदद्वयसम्बन्धिवर्णद्वयापेक्षमेव भवति। किमर्थमिति चेत् तत्र को इति पदं, तत्र ओकारः तदेकं पदं, सिचतु इति अपरं पदम्, पूर्वस्मिन् पदे को इति ओकारे को इति पूर्वपदम् अस्ति, तत्र निमित्तमस्ति, अत्र इदानीं कार्यं प्राप्नोति, कार्यं प्रापयति। अतः एतदपि पदद्वयसम्बन्धी वर्णद्वयापेक्षमस्ति। अतः षत्वमपि यथा एकादेशः बहिरङ्गः भवति तद्वत् षत्वमपि बहिरङ्गं भवति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अत्र प्राप्तिः नास्ति। अतः षत्वग्रहणं ज्ञापकं न भवति इति। अत्र पुनः एवं शङ्का क्रियते, कोऽसिचतु इत्यत्र एकादेशः कृतः खलु। एकादेशविषये सर्वत्र अन्तादिवच्च इति सूत्रम् आगच्छति। अन्तादिवच्च इति सूत्रम् एवं बोधयति, योऽयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् भवति इति बोधयति। प्रकृते अत्र यः एकादेशः एङः पदान्तादिचनेन पूर्वरूपं कृतं तस्य पूर्वरूपस्य पूर्वान्तवद्भावे सति को इति पदं भवति, सिचत् इति अपरं पदं भवति। तदानीं सिचत् इत्यत्र विद्यमानः यः सकारः पदाद् सिचत् इत्यस्य चुप्तिङन्तं पदम् इत्यनेन पदसंज्ञा अस्ति। पदसंज्ञायाः सत्वात् पदादौ अत्र सकारः अस्ति। अतः अस्य सकारस्य सात्पदाद्योः इत्यनेन षत्वनिषेधः प्राप्नोति। षत्वनिषेधः सात्पदाद्योः इत्यनेनैव सिद्धे इदं सूत्रं व्यर्थं, सूत्रे षत्वतकोरसिद्धा इति सूत्रे षत्वग्रहणं व्यर्थं, तद्व्यर्थीभूय परिभाषां ज्ञापयति इति वक्तुं शक्यते खलु। इति चेत् तत्र भवता किं कृतं, तत्र एकादेशस्य पूर्वान्तवद्भावः स्वीकृतः। एकादेशस्य पूर्वान्तवद्भाव एव अत्र स्वीकर्तव्यः इत्यत्र किं प्रमाणं, परादिवद्भावोऽपि स्वीक्रियते। तथा चेत् किं भवति, कु ओसिचत्, कु ओसिचत्, कु इति पदम् ओसिचत् इति परादिवद्भावेन ओसिचत् इति पदं भवति। तदानीं पदादौ सकारः नास्त्येव, अतः सकारस्य षत्वं प्राप्नोति। प्राप्ते षत्ववारणाय सूत्रे अत्र षत्वतकोरसिद्धा इति सूत्रे षत्वग्रहणम् आवश्यकमेव। अतः षत्वग्रहणस्य वैर्ध्यमेव नास्ति ज्ञापकत्वं वक्तुम् इति। पुनः वस्तुतः परिशीलयामश्चेत् षत्वविधायकानि सूत्राणि सर्वाण्यपि त्रिपाद्यामेव सन्ति। अतः पूर्वम् उक्तमेव, यदि अन्तरङ्गं कार्यं त्रैपादिकमस्ति चेत् तदानीं पूर्वत्रासिद्धम् इत्यनेन त्रिपाद्याः असिद्धत्वबोधनात् तत्र परिभाषायाः लिङ्गाभावात् त्रिपाद्यां न प्रवर्तते इत्युक्तम्। अतः षत्वविषये अत्र षत्वस्य अन्तरङ्गत्वेपि त्रैपादिकत्वात् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अत्र न प्रवर्तते। अतः षत्वग्रहणं व्यर्थं नास्ति, तस्य वैर्ध्यमुक्त्वा ज्ञापकत्वकथनं न घटते इति। अत्र परिभाषायाः अर्थम् इदानीं किञ्चित् परिशीलयामः। न अजानन्तर्ये बहिष्ट्वप्रक्लुप्तिः इत्यस्ति। अत्र बहिष्ट्वप्रक्लुप्तिः इत्यस्ति। बहिष्ट्वस्य
प्रक्लुप्तिः बहिष्त्वप्रक्लुप्तिः बहिष्त्वस्य प्रक्लुप्तिः बहिष्त्वप्रक्लुप्तिः बहिषः भावः बहिष्त्वम् इति बहिषः भावः बहिष्त्वम् इत्यर्थे बहिस् शब्दात् तस्य भावस्त्वतलौ इति सूत्रेण त्वप्रत्ययः त्वप्रत्यये सति बहिस् त्वा इति स्थिते इदानीं सकारस्य ह्रस्वात्तादौ तद्धिते इत्यनेन तादितद्धितत्वा तत्परकत्वात् बहिस् इत्यत्र सकारस्य षत्वे सति तदनन्तरं तकारस्य ष्टुत्वे बहिष्त्वम् इति भवति बहिषः भावः बहिष्त्वम् इति बहिष्त्वं नाम बहिरङ्गम् इत्यर्थः प्रक्लुप्तिः इत्यत्र प्र इत्युपसर्गपूर्वक क्लुपधातोः स्त्रियां तिन् इति सूत्रेण तिन् प्रत्ययः भावे अतः प्रक्लुप्तिः इत्यस्य प्राप्तिः इत्यर्थः अचः आनन्तर्यम् अजानन्तर्यं तस्मिन् अजानन्तर्ये असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषाम् उक्त्वा तदनन्तरं नाजानन्तर्ये वक्ष्यामि इति कथनात् तत्रत्यं अन्तरङ्गे इति पदम् अत्र अनुवर्तते तच्च पदम् अजानन्तर्ये इत्यस्य विशेषणम् एवञ्च अजनिश्च अन्यानन्तर्यनिमित्तके अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गशास्त्रस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं न इति परिभाषार्थः लभ्यते केचन एवं वदन्ति अचोः आनन्तर्यम् अजानन्तर्यम् इति अचः आनन्तर्यम् अजानन्तर्यम् इति विग्रहः पूर्वम् अस्माभिः प्रदर्शितः केचन अचोः आनन्तर्यम् अजानन्तर्यम् इति वदन्ति तन्न तथा चेत् इदानीम् अक्षद्युः इत्यत्रैव परिभाषासञ्चारः स्यात् तत्र कथम् इति चेत् दि इत्यत्र उकारः दि इत्यत्र इकारः अस्ति अनन्तरम् उकारः अस्ति नाम अचोः आनन्तर्यम् उभयोः अन्तरङ्गबहिरङ्गयोः उभयोः इति चेत् तदानीम् अक्षद्युः इत्यत्रैव परिभाषासञ्चारः न स्यात् अतः परिभाषार्थः एवं फलति अजनिश्च अन्यानन्तरनिमित्तके अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं न इत्येव अर्थः अन्तरङ्गे एव अजानन्तरी इत्यस्य अन्वयः इति शास्त्रकाराणां निश्चयः ग्रन्थकर्तुः नागेशस्य च आशयः अजनिष्ठ इति विशेषणम् अन्तरङ्गस्य इति कथनात् पचावेदम् इत्यत्र नास्ति दोषः तत्र हि पचावेदम् इत्यत्रापि वाक्यसंस्कारपक्षे एव स्वीकर्तव्यः अत्र पचाव इति रूपं कथं भवति इति किञ्चित् परिशीलनीयं पचाव इति पचधातोः लोट् लकारस्य उत्तमपुरुष द्विवचने परस्मैपदे वस् प्रत्ययः पच पच वस् इति स्थिते कर्तरि शप् इत्यनेन शप् प्रत्ययः भवति पच वस् इत्यस्ति इदानीम् अयं लोट् लकारः लोटो लङ्वतु इत्यनेन अतिदेशात् अत्र सकारस्य नित्यङ्गितः इत्यनेन लोपः लोपे सति पच वा इत्यस्ति अयं लोट् लकारः खलु अतः आडुत्तमस्य पिच्च इत्यनेन आडागमे सति पचावा आडागमे पचावा इति रूपं भवति तदनन्तरम् इदम् इत्यनेन अस्य योगे सति पचावे आद्गुणः इत्यनेन गुणे पचावेदम् इति रूपं भवति अत्र एकादेशः गुणः कृतः गुणस्य अन्तादिवच्च इत्यनेन पूर्वान्तवद्भावे सति पचावे इति पदं भवति इदानीं पूर्वं पचावा इति लोड् उत्तमपुरुष पचावा इति तिङन्तं पदं भवति खलु इदानीं पचावे इत्यपि लोट् उत्तमपुरुष भवति तदानीं तस्य एत ऐ
लोडुत्तमस्य एत ऐ स्यात् इत्यनेन ऐकारे ऐकारः प्राप्नोति। प्राप्ते इदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गे अयादेशे कर्तव्ये बहिरङ्गस्य पदद्वयसम्बन्धिवर्णद्वयापेक्षस्य एकारस्य गुणस्य असिद्धत्वेन अत्र एकार अभावात् एत ऐ इत्यनेन अयादेशः न भवति इत्युक्तम्। यदि नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषायाम् अज्निष्ट अन्यानन्तर्यनिमित्तकत्वं यदि अन्तरङ्गशास्त्रस्य यथा तद्वत् बहिरङ्गशास्त्रस्यापि स्वीकारे अज्निष्ट अन्यानन्तर्यनिमित्तकत्वम् अत्र बहिरङ्गशास्त्रस्य अस्ति। यतोहि गुणः अकार इकारयोः स्थाने कृतः खलु। अकारः इकारः उभौ वर्णौ अत्र उभौ वर्णौ अचौ स्तः। अतः अज्निष्ट अन्यानन्तरनिमित्तकम् बहिरङ्गशास्त्रं गुणः भवति। तदानीं गुणस्य असिद्धत्व अभावे इदानीम् एत ऐ इत्यनेन ऐकारः स्यात्। अतः ग्रन्थकारेण केवलम् अज्निष्ट अन्यानन्तरनिमित्तकत्वम् अन्तरङ्गशास्त्रस्यैव इति उक्तम्। इति कथनात् इदानीं किं भवति? अत्र अज्निष्ट अन्यानन्तरनिमित्तकत्वं बहिरङ्गशास्त्रस्य अस्ति। अतः अत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः प्रवृत्तिः न भवति। अतः अत्र एकार अभावेन ऐत्वं न भवति। एवञ्च अर्थविवरणवेला अस्याः परिभाषायाः अर्थविवरणवेलायाम् अज्निष्ट अन्यानन्तरनिमित्तके अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इत्येव वक्तव्यम्।